Hare Krishna, everyone. We are all learning Prahaladakrit Narasimha Stotram from Padma Purana. We have learned 9 verses so far, and today we will start from the 10th verse. Repeat after me. Mayan yantra, mayan yatra, mayan yatra, tatha shesha, bhuteshu, bhuvaneshu cha, tavaiva, vyaptir, aishwarya, guna, samsuchiki, prabho. Mayan yatra tatha shesha, bhuteshu bhuvaneshu cha, tavaiva vyaptir aishwarya, guna samsuchiki prabho. Line by line. Mayan yatra tatha shesha, bhuteshu bhuvaneshu cha. Tavaiva vyaptir aishwarya guna samsuchiki prabho. Pura shlok. Mayan yatra tatha shesha, bhuteshu bhuvaneshu cha. Tavaiva vyaptir aishwarya guna samsuchiki prabho. Whether it is in me or in any other beings across all the worlds, it is truly only your all-pervading presence that manifests, O Lord of Majesty. Mayan yatra tatha shesha, mayan yatra tatha shesha, bhuteshu bhuvaneshu cha, bhuteshu bhuvaneshu cha, tavaiva vyaptir aishwarya, tavaiva vyaptir aishwarya, guna samsuchiki prabho. Guna samsuchiki prabho. Line by line. Mayan yatra tatha shesha, bhuteshu bhuvaneshu cha. Mayan yatra tatha shesha,
भूतेषु भुवनेषु च तवैव व्याप्तिर्ऐश्वर्य गुणसंसूचिके प्रभो प्रभो तवैव व्याप्तिर्ऐश्वर्य गुणसंसूचिके प्रभो पूरा श्लोक मय्यन् यत्र तथा शेष भूतेषु भुवनेषु च तवैव व्याप्तिर्ऐश्वर्य गुणसंसूचिके प्रभो प्रभो मय्यन् यत्र तथा शेष भूतेषु भुवनेषु च तवैव व्याप्तिर्ऐश्वर्य गुणसंसूचिके प्रभो वर्स नंबर 11 त्वां योगिनः चिन्तयन्ति त्वां यजन्ति च याजकाः हव्य कव्य भोगे कस्त्वं पितृदेव स्वरूपधृक् त्वां योगिनश्चिन्तयन्ति त्वां यजन्ति च याजकाः हव्यकव्य भुगे कस्त्वं पितृदेव स्वरूपधृक् लाइन बाय लाइन त्वां योगिनश्चिन्तयन्ति त्वां यजन्ति च याजकाः हव्यकव्य भुगे कस्त्वं पितृदेव स्वरूपधृक् पूरा श्लोक त्वां योगिनश्चिन्तयन्ति त्वां यजन्ति च याजकाः हव्यकव्य भुगे कस्त्वं पितृदेव स्वरूपधृक् The yogis contemplate you in meditation. The priests worship you through sacrifices. You alone partake of offerings to gods and ancestors. You who have assumed their very forms. Tvam yoginas chintayanti
त्वां योगिनश्चिन्तयन्ति त्वां योगिनश्चिन्तयन्ति त्वां यजन्ति च याजकाः त्वां यजन्ति च याजकाः हव्य कव्य भुगे कस्त्वम् हव्य कव्य भुगे कस्त्वम् पितृदेव स्वरूपधृक् पितृदेव स्वरूपधृक् त्वां योगिनश्चिन्तयन्ति त्वां यजन्ति च याजकाः त्वां योगिनश्चिन्तयन्ति त्वां त्वां योगिनश्चिन्तयन्ति त्वां यजन्ति च याजकाः योगिनश्चिन्तयन्ति त्वां यजन्ति च याजकाः हव्य कव्य भुगे कस्त्वं पितृदेव स्वरूपधृक् हव्य कव्य भुगे कस्त्वं पितृदेव स्वरूपधृक् पूरा श्लोक त्वां योगिनश्चिन्तयन्ति त्वां यजन्ति च याजकाः हव्य कव्य भुगे कस्त्वं पितृदेव स्वरूपधृक् त्वां योगिनश्चिन्तयन्ति त्वां यजन्ति याजकाः हव्यभुगे कस्त्वं पितृदेव स्वरूपधृक् त्वां योगिनश्चिन्तयन्ति त्वां यजन्ति च याजकाः हव्य कव्य भुगे कस्त्वं पितृदेव स्वरूपधृक् त्वां योगिनश्चिन्तयन्ति त्वां यजन्ति वर्स नंबर 12 रूपम महत्ते स्थितमत्र विश्वं ततश्च सूक्ष्मं जगदेतदीश जगदेतदीश रूपाणि सूक्ष्माणि सूक्ष्माणि सूक्ष्मणि च सूक्ष्मणि च it must be माणी MA elongate क्या वो ऊपर लाइन होना चाहिए रूपाणि सूक्ष्माणि च भूतभेदाः तेष्वन्तर आत्माख्यम् अतीव सूक्ष्मम् लाइन बाय लाइन
रूपं महत्ते स्थितमत्र विश्वं रूपं महत्ते विश्वम् विश्वं ततश्च सूक्ष्मं जगदेतदीश ततस्सूक्ष्मं जगदेतदीश तदीश रूपाणि सूक्ष्माणि च भूतभेदाः रूपाणि सर्वाणि च भूतभेदाः भेदाः भेदाः तेष्वन्तरात्माख्यम् अतीव सूक्ष्मम् अतीव सूक्ष्मम् और एक बार तेष्वन्तरात्माख्यम् अतीव सूक्ष्मम् अतीव सूक्ष्मम् तेष्वन्तरात्माख्यम् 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 अतीव सूक्ष्मम् अतीव सूक्ष्मम् तेष्वन्तरात्माख्यम् अतीव सूक्ष्मम् अतीव सूक्ष्मम् दो लाइन रूपं महत्ते स्थितमत्र विश्वं ततश्च सूक्ष्मं जगदेतदीश रूपं महत्ते ततश्च सूक्ष्मं जगदेतदीश और एक बार रूपं महत्ते स्थितमत्र विश्वं ततश्च सूक्ष्मं जगदेतदीश रूपं महत्ते सूक्ष्मं जगदेतदीश रूपाणि सर्वाणि च भूतभेदाः तेष्वन्तरात्माख्यम् अतीव सूक्ष्मम् रूपाणि सर्वाणि च भूतभेदाः तेष्वन्तरात्माख्यमतीव सूक्ष्मम् वन मोर टाइम रूपाणि सूक्ष्माणि च भूतभेदाः तेष्वन्तरात्माख्यम् अतीव सूक्ष्मम् रूपाणि सर्वाणि च भूतभेदाः तेष्वन्तरात्माख्यमतीव सूक्ष्मम् पूरा श्लोक रूपं महत्ते स्थितमत्र विश्वं ततश्च सूक्ष्मं जगदेतदीश रूपाणि सर्वाणि च भूतभेदाः तेष्वन्तरात्माख्यम् अतीव सूक्ष्मम् रूपं महत्ते स्थितमत्र विश्वं ततश्च सूक्ष्मं जगदेतदीश रूपाणि सर्वाणि च भूतभेदाः तेष्वन्तरात्माख्यम् अतीव सूक्ष्मम् वन मोर टाइम रूपं महत्ते स्थितमत्र विश्वं ततश्च सूक्ष्मं जगदेतदीश रूपाणि सूक्ष्माणि च भूतभेदाः तेष्वन्तरात्माख्यम् अतीव सूक्ष्मम् रूपं महत्ते स्थितमत्र विश्वं ततश्च सूक्ष्मं जगदेतदीश रूपाणि सर्वाणि च भूतभेदाः तेष्वन्तरात्माख्यम् अतीव सूक्ष्मम् Translation. Your vast form is established as this entire visible universe, and subtler still is this entire creation. O Lord,
all the forms and distinctions among beings, within them you reside as their innermost self, supremely subtle. This shloka is in Trishtup Chandas, the other tune of Bhagavad Gita. Rupam mahatte sthitamatra vishvam. Rupam mahate mahate sthitamatra vishwam. Rupam mahatte sthitamatra vishvam. Rupam mahate sthitamatra sthitamatra vishwam. vishwam. Tatascha sukshmam jagadetadisha. Tatascha sukshmam jagadetadisha. Tatascha sukshmam jagadetadisha. Tatascha sukshmam jagadetadisha. Rupani sarvani cha bhuta bhedaha. Rupani sarvani cha bhuta bhedaha. Rupani sukshmani cha bhuta bhedaha. Rupani sukshmani cha bhuta bhedaha. Teshvantaratmakyam ativa sukshmam. Teshvantaratmakyam ativa sukshmam. Teshvantaratmakyam ativa sukshmam. Teshvantaratmakyam ativa sukshmam. दो लाइन एक साथ. रूतम महत्ते स्थितमत्र विश्वम ततश्च सूक्ष्मं जगदेतदीश. Rupam mahate sthitamatra vishwam tatascha sukshmam jagadetadisha. रूपम महत्ते स्थितमत्र विश्वम ततश्च सूक्ष्मं जगदेतदीश. Rupam mahate sthitamatra vishwam tatascha sukshmam jagadetadisha. रूपाणि सूक्ष्माणि च भूतभेदाः तेष्वन्तरात्माख्यम् अतीव सूक्ष्मम्. Rupani sukshmani cha bhuta रूपाणि सूक्ष्माणि च भूतभेदाः तेष्वन्तरात्माख्यम् अतीव सूक्ष्मम्. Rupani sukshmani cha bhuta पूरा श्लोक. रूपम महत्ते स्थितमत्र विश्वम ततश्च सूक्ष्मं जगदेतदीश. रूपाणि सूक्ष्माणि च भूतभेदाः तेष्वन्तरात्माख्यम् अतीव सूक्ष्मम्. रूपं महत् ततश्च सूक्ष्मं जगदेतदीश. रूपाणि च One more time. रूपम महत्ते स्थितमत्र विश्वम ततश्च सूक्ष्मं जगदेतदीश. रूपाणि सूक्ष्माणि च भूतभेदाः तेष्वन्तरात्माख्यम् अतीव सूक्ष्मम्. Rupam mahate sthitamatra vishwam tatascha sukshmam jagadetadisha. Rupani sukshmani cha bhuta bhedaha teshvantaratmakyam ativa sukshmam. Verse number 13. Tasmat cha
तस्माच्च सूक्ष्मादि सूक्ष्मादि विशेषणानाः पहला ना है वो ना है और दूसरा है ना है. Okay, note the difference. See the English version, Hindi version. तस्मात् च सूक्ष्मादि विशेषणानाः. ये सेकंड लाइन में म से शुरू हो रहा है. So the first should be yam should be the end. Okay. So make correction. यम करो. H के जगह में यम करो. तस्माच्च सूक्ष्मादि विशेषणानाम्. तस्माच्च सूक्ष्मादि विशेषणानाम् अगोचरे यत् परमात्मा रूपम किम अप्यचिन्त्यम तव रूपम अस्ति तस्मै नमस्ते पुरुषोत्तमाय. लाइन बाय लाइन. तस्माच्च सूक्ष्मादि विशेषणानाम् तस्माच्च सूक्ष्मादि विशेषणानाम् अगोचरे यत् परमात्म रूपम् किम अप्यचिन्त्यं तव रूपमस्ति तस्मै नमस्ते पुरुषोत्तमाय. दो लाइन. तस्माच्च सूक्ष्मादि विशेषणानाम् अगोचरे यत् परमात्म रूपम् किम अप्यचिन्त्यं तव रूपमस्ति तस्मै नमस्ते पुरुषोत्तमाय. पूरा श्लोक. तस्माच्च सूक्ष्मादि विशेषणानाम् अगोचरे यत् परमात्म रूपम् किम अप्यचिन्त्यं तव रूपम् अस्ति तस्मै नमस्ते पुरुषोत्तमाय. Translation. Beyond even that subtle self is your supreme form, beyond all attributes and thought, that ineffable, inconceivable form. To that I offer my salutations to you, the Supreme Person, Purushottama. This is also in Rishta Chandas.
तस्माच्च सूक्ष्मादिविशेषणानाम् तस्माच्च तस्माच्च सूक्ष्मादिविशेषणानाम् तस्माच्च सूक्ष्मादिविशेषणानाम् तस्माच्च सूक्ष्मादिविशेषणानाम् अगोचरे यत् परमात्मरूपम् अगोचरे अगोचरे यत्परमात्मरूपम् अगोचरे यत् परमात्मरूपम् अगोचरे यत्परमात्मरूपम् किम् अप्यचिन्त्यं तव रूपमस्ति किम् अप्यचिन्त्यं तव रूपमस्ति किमप्यचिन्त्यं तव रूपमस्ति किम् अप्यचिन्त्यं तव रूपमस्ति तस्मै नमस्ते पुरुषोत्तमाय तस्मै नमस्ते पुरुषोत्तमाय तस्मै नमस्ते पुरुषोत्तमाय तस्मै नमस्ते पुरुषोत्तमाय दो लाइन तस्माच्च सूक्ष्मादिविशेषणानाम् अगोचरे यत् परमात्मरूपम् तस्माच्च सूक्ष्मादिविशेषणानाम् अगोचरे यत्परमात्मरूपम् तस्माच्च सूक्ष्मादिविशेषणानाम् अगोचरे यत् परमात्मरूपम् हेलो तस्माच्च सूक्ष्मादिविशेषणानाम् अगोचरे यत्परमात्मरूपम् Please mute the person we stop. किमप्यचिन्त्यं तव रूपमस्ति तस्मै नमस्ते पुरुषोत्तमाय किमप्यचिन्त्यं तव रूपमस्ति तस्मै नमस्ते पुरुषोत्तमाय किमचिन्तयं तव रूपमस्ति तस्मै नमस्ते पुरुषोत्तमाय पूरा श्लोक तस्माच्च सूक्ष्मादिविशेषणानाम् अगोचरे यत् परमात्मरूपम् किमप्यचिन्त्यं तव रूपमस्ति तस्मै नमस्ते पुरुषोत्तमाय तस्मै नमस्ते पुरुषोत्तमाय One more time. तस्माच्च सूक्ष्मादिविशेषणानाम् अगोचरे यत् परमात्मरूपम् किमप्यचिन्त्यं तव रूपमस्ति तस्मै नमस्ते पुरुषोत्तमाय किमप्यचिन्त्यं तव रूपमस्ति तस्मै नमस्ते पुरुषोत्तमाय आज सीखा हुआ श्लोक एक बार मेरे से पारायण होगा all of you just listen verse number 10 verse number 10 मयत्र तथा शेष भूतेषु भुवनेषु च तवैव व्याप्तिरैश्वर्य गुणसंसूचिकी प्रभो verse number 11
त्वां योगिनश्चिन्तयन्ति त्वां यजन्ति च याजकाः हव्यकव्यभुगे कस्त्वं पितृदेव स्वरूपदृक्. Verse number 12. रूपं महत्ते स्थिरमत्र विश्वं ततश्च सूक्ष्मं जगदेतदीश रूपाणि सूक्ष्माणि च भूतभेदाः तेष्वन्तरात्माख्यमतीव सूक्ष्मम्. Verse number 13. तस्माच्च सूक्ष्मादिविशेषणानाम् अगोचरे यत् परमात्मरूपम् किमप्यचिन्त्यं तव रूपमस्ति तस्मै नमस्ते पुरुषोत्तमाय. Repeat after me. Hare Krishna, Hare Krishna, Hare Krishna, Hare Krishna, Krishna Krishna, Hare Hare, Krishna Krishna Krishna, Hare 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 Rama, Hare Rama, Hare Rama Hare Hare Rama Rama Rama, Hare Hare, Rama Rama.